मन्मत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाकृता समस्तस्फटिकमणिनिलयमौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरभ्रैरुपरिविलसितैः मुक्तपीयूषवर्षैः आनन्दीनां पुनीयाधरिणयकदाशन्ति अन्तस्तं यस्य विश्वं सुरनरगगो भोगि गन्धर्वदैत्यैः चित्रं ब्रह्म ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं वेदवदनं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् अनेकरूपरूपाय विष्णवे सर्वविष्णवे ससङ्गचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुभेषणं सहारवर्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसादशोभितं छायायामकारिदासस्य हेमसिंहासनोपरीम् आसीनममुदश्यामम् आयदाशमलङ्कृतं चन्द्राननं सदुर्बाहुं श्रीवत्सान्वितवक्षसं रुक्मिणीं सत्यभामाभ्यां सहितं कृष्णमाश्रये। हरि ओम्। विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहो श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानोद्भूतादिर्निधिरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः